श्री परमात्मने नमः अथ पञ्चमो पञ्चदशो अध्यायः पुरुषोत्तम योगः श्री भगवानुवाच ऊर्ध्वमूलं दश शाखं अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्थौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नरोपमस्येह तथोपलभ्यते नान्तो न चादेर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्त्वा ततः प्रदन् तत्परिमार्गितव्यम् यस्मिन् गतान् निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथौ प्रवृत्तिः प्रसृता पुराणी निर्मानमोहा जितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्त्यमूढाः पदमव्ययम् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनश्चष्टानिन्द्रियाणि प्रकृतिस्तानि कर्षति शरीरं यदवाप्नोति यच्छाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं प्राघ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ व्यापि गुञ्जानं वा गुणान्वितः विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यथन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यथन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः यदादित्यगथन्त्वजः जगद्वासयतेऽखिलं यच्छन्द्रमसि यच्छाग्नौ तत्तेजो विद्धिमामकं गामाविश्यच भूतानि धारयाम्यहमोजसा पुष्टामि औषधिश्चौषधिः सर्वाः सोमो भूत्वरसात्मकः
अहौ वैश्वानरो भूत्वा प्राणिन्देहमश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिज्ञानमाप्नु मनमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेद विदेव चाहम् द्वौ विमौ पुरुषौ लोके क्षराश्चाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभत्यौ व्यय ईश्वरः यस्मात्क्षरमतितो हम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् स सर्वविद्वजतीमाम् सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।